यत्पुरुषं यथरुः अपिराव्यकल्पयन् उभङ्गिमस्य गौ बाहो काभूरोपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहोराजव्यः कृतः घोरोरथस्य गतरयेष्यः अभ्यागोषोत्रोमजायत चन्द्रभावनसो जातः चक्षासोरयोमजायत मुखाविन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यावेरन्तरिक्षो शेषाभ्यौरमवर्तत अध्याम्भोभिर्यस्रोत्रान् तथा लोकान् वहल्वयन् वेदाहवेदं वरुणं महात्मौ आदित्यवलिनो समतः परस्तात् तमेवं विद्वानमृतैरावते नान्यः पन्थाविद्यते जनाय प्रजापतिश्चरति हन्तः अजायमानो बहुधा विजायते तस्य धेराः परिजानन्ति तदं ब्राह्मं जनयन्तः देवाग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवानसम्मते एस्तवे रश्मे श्रवत्यो अहोरात्रे पार्श्वे नक्षत्रारिहोपो अश्विनौ व्याप्तौ इष्टौ मरिहार अहं मरिहार सर्वं मरिहार तच्छन्यो रावणेमहे घातो यज्ञभवजे वैरे स्वस्ति नस्परः स्वस्तवमारह्योत्याजा स्वयं भूत्वाभो अभिवादिषः कृष्णचरषरस्सहरस्सः अग्निरिव मन्यद्विषिणः सहस्रसेनान्वेणः सहुरेहोतजेभि हत्वा शत्रून् विभजस्ववेदबोध निरालो विबुधोस्मात् सहस्रमन्यामधिमन्यवेभितो विषं विषं वाजुभाजे सुभ्यजाधे अगर्तरुद्वजा अजं जीवन्नघ्वाशो विजादाजगन्महे विजयशगविन्द्रजिवानभद्रहो स्मरो प्राजधीमहि तन्नो हनुमान् प्रचोदयात् मन्युराजाय विद्महे तामसपुत्राय धीमहि तन्नो मन्य होना सर अभी है ना सर वो बाइक ला वो गाली दे दो रेडी आज सुबह